వరలక్ష్మి వ్రతం సందర్భంగా అమ్మవారికి మరియు ముత్తైదువులకు వాయనం ఇచ్చుకున్నటా పుచ్చుకునుట జరిగినది కావున అమ్మవారికి నా తరపున కృతజ్ఞతలు తెలియజేయాలనుకుంటున్నాను పాట రూపంలో సుందరి మాధవి చంద్ర సహోదరి పాఠరూపంలో वेदनुते मञ्जुलभाषिनिवेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदपालय माम् आदिलक्ष्मि सदपालय ऐकलिकल्मशनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदाहिनि अम्बुजवाहिनि देवगणाश्रितपादयुते जय जय हेमधुसूदनकामिनि दान्यलक्ष्मि सदपालय मां दान्यलक्ष्मि सदपालय मां जय वरवर्षिणि वैष्णविमार्गविमन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रदज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि पादयुते। जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सदपालय मा धैर्यलक्ष्मिसदपालय मां जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये हृदगजतुर्गपदादिसमामृतपरिजनमन्दितलोकनुते हरिहर ब्रह्मसुपूजितसेविततापनिवारिणि पादयते जय जय हे मधुसूदनकामिनि गजलक्ष्मी सदपालय मां गजलक्ष्मी सदपालय माम् मोहिनि च कृनिरागविवर्दिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि सप्त सर्वभूषितगाननु सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि सद पालय मां सन्तानलक्ष्मि सदपालय माम्